मदरे नमो नमो रुद्राय तथाविने क्षेत्राणां मदरे नमो नमः श्रोताय हन्त्याय वनानां मदरे नमो नमो रोहिताय स्तपतये वृक्षाणां मदरे नमो नमो मन्त्रिणे वाणिजाय गक्षाणां मदरे नमो नमो भुवन्तरे वारिवस्कृताय औषधीनां मदरे नमो नम उच्चैर्घोषाय क्रन्दगिते पत्तीनां मदरे नमो नमः कृष्णवेदाय धावते सत्वनां मदरे नमः नमः सहमानाय व्याधिनां व्याधिनीनां मदरे नमो नमः ककुभाय निषङ्गिणे स्तेनानां मदरे नमो नमो निषङ्गिण इषुधिमते तस्कराणां मदरे नमो नमो वञ्चते परिवञ्चते स्ताजूनां मदरे नमो नमो निषेरवे परिचराजारण्यानां मदरे नमो नमः श्रुकाविभ्यो जिघाकुंसद्भ्यो मुष्णतां मदरे नमो नमो जिमद्भ्यो रक्तञ्जरद्भ्यः प्रकृन्तानां मदरे नमो नमो उष्णीषिणे गिरिचराजकुलुञ्चानां मदरे नमो नम इषुमद्भ्यो धन्वाभिभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिरधानेभ्यश्च वो नमो नम आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नमः आशीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वमद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः शवाभ्यः शभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नमः व्याधिनीभ्यो विविध्यन्तीभ्यश्च वो नमो नमः उगणाभ्यस्त्रिगुंहतीभ्यश्च वो नमो नमो कृत्सेभ्यो कृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो राधापतिभ्यश्च वो नमो नमः श्रेराभ्यः श्रेरानिभ्यश्च वो नमो नमः शत्रुभ्यः संग्रहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषुकृभ्यो धन्वकृभ्यश्च वो नमो नमो मृगजुभ्यश्वनिभ्यश्च वो नमो नमः स्वभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च श्रीकण्ठाय च नमः कवर्धिने च विजप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च विविष्टाय च नमो मीढुष्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयते च नमो वृद्धाय च संवृध्वने च नमो ग्रियाय च प्रथमाय च नम आशवे च अजिराय च नमः शीघ्रियाय च सीभ्याय च नम ऊर्म्याय च वस्वन्याय च नमः स्रोतस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापगल्भाय च नमो जघन्याय च बुद्ध्रियाय च नमः सोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमो वर्वर्याय च खल्याय च नमः श्लोक्याय चावसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय चासुरधाय च नमः सूराय चावभिन्दते च नमो वर्मिणे च वरूधिने च नमो विल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हरण्याय च नमो दृष्णवे च प्रमुरुषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे चेषुधिमते च नमस्तीक्ष्णे सवे चायिने च नमः स्वायुधाय च स्वधन्वने च नमः श्रुत्याय च वत्स्याय च नमः काट्याय च नीप्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वर्ष्याय चावर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः जीद्रियाय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुवाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये च
नमो उग्रागित भीमागित नमो अग्रे वधायित दूरे वधागित नमो हल्द्रे जनीयते नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्करागित मयस्करागित नमः शिवागित शिवतरागित नमस्तीर्थ्यागित कौल्यागित नमः पार्यागित वार्यागित नमः प्रतरणाय चोत्तरणागित नमः आतार्यागित लाद्यागित नमः शिष्यागित भेन्यागित नमः श्रीगत्यागित प्रवाह्यागित नमः ईरिण्यागित प्रपत्यागित नमः किगोंगलागित क्षयणागित नमः कवर्दिने च पुलस्तदे च नमो गोष्ठ्यागित गृह्यागित नमस्तल्प्यागित गेह्यागित नमः काट्यागित गह्वरेष्ठागित नमो हरदय्यागित निवेश्यागित नमः पागुंधव्यागित रजस्यागित नमः शुष्क्यागित हरित्यागित नमो लोप्यागितोलोप्य